ॐ दुर्गायै नमः ॐ शिवायै नमः ॐ महालक्ष्म्यै नमः ॐ महागौर्यै नमः ॐ चण्डिकायै नमः ॐ सर्वज्ञायै नमः ॐ सर्वलोकेश्यै नमः ॐ सर्वकर्मफलप्रदायै नमः ॐ सर्वतीर्थमयायै नमः ॐ पुण्याय नमः ॐ देवयोनये नमः ॐ अयोनिजायै नमः ॐ भूमिजायै नमः ॐ निर्गुणाय नमः ॐ आधारशक्त्यै नमः ॐ अनीश्वर्ये नमः ॐ निर्गुणाय नमः ॐ निरहङ्काराय नमः सर्वगर्वविमर्दिन्यै नमः ॐ सर्वलोकप्रियायै नमः ॐ वाण्यै नमः ॐ सर्वविद्याधिदेवतायै नमः ॐ पार्वत्यै नमः ॐ देवमात्रे नमः ॐ वनीष्यै नमः ॐ विन्ध्यवासिन्यै नमः तेजोवत्ये नमः ॐ महामात्रे नमः ॐ कोटिसूर्यसमप्रभायै नमः ॐ देवतायै नमः ॐ वह्निरूपायै नमः ॐ सतेजसे नमः ॐ वर्णरूपिण्यै नमः ॐ गुणाश्रयायै नमः गुणमध्यायै नमः ॐ गुणत्रयविवर्जितायै नमः ॐ कर्मज्ञानप्रदायै नमः ॐ कान्तायै नमः ॐ सर्वसंहारकारिण्यै नमः ॐ धर्मज्ञानायै नमः ॐ धर्मनिष्ठायै नमः ॐ सर्वकर्मविवर्जितायै नमः कामाख्यै नमः ॐ कामासंहन्त्यै नमः ॐ कामक्रोधविवर्जितायै नमः ॐ शाङ्कर्यै नमः ॐ शाम्भव्यै नमः ॐ शान्तायै नमः ॐ चन्द्रसूर्याग्निलोचनायै नमः ॐ सुजयायै नमः जयायै नमः ॐ भूमिष्ठ